सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्। श्रीगुरुभ्यो नमः। मूकपञ्चशति कटाक्षशतकम्। मोहान्धकारनिवहं विनिहन्तुमीडे मूकात्मनामपि महाकविता वदान्यान्। श्रीकाञ्चिदेश शिशिरीकृतिजागरूकान् एकाम्रनाथतरुणी करुणावलोकान्। मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचि शिक्षणदक्षिणानि। कामाक्षि कल्पित जगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि। आनङ्गतन्त्रविधि दर्शितकौशलानाम् आनन्दमन्द परिगूर्णितमन्तराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि केलति कटाक्ष निरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामाञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन। साहाय्यकं गतवती मुहुरुर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः। अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसम् आनयतां प्रकाशम्। कालान्धकारसुषमां कलयन्दिगन्ते कामाक्षि कोमलकटाक्ष निशागमस्ते। ताटाङ्कमौक्तिकरुचाङ्कुर दन्तकान्तिः कारुण्यहस्तिप शिखामणिनादिरूढः उन्मूलयत् अशुभपादपम् अस्मदीयं कामाक्षि तावककटाक्ष मतङ्गजेन्द्रः। छायाभरेण जगतां परितापहारी ताटङ्करत्नमणि तल्लजपल्लवश्रीः। कारुण्यनाम विकिरन् मकरन्दजालं कामाक्षि राजति कटाक्ष सुरद्रुमस्ते। सूर्याश्रय प्रणयिनी मणिकुण्डलांशु लौहित्यकोकणद काननमाननीया। यान्ति तव स्मरहराननकान्तिसिन्धुं कामाक्षि राजति कटाक्ष कलिन्दकन्या। प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलास कलापुरन्द्री। सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमणयोः इदमैकमत्यं। यान्ति सदैव मरुताम् अनुकूलभावम्। भ्रूवल्लिशक्रदणुः उल्लसितारसार्द्रा कामाक्षि कौतुक तरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्बसि स्मितमये तपनात्मजेव गङ्गाधरोरसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्ष रुचिच्चटाते संस्कारतः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियाम् उपभोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूः श्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयतेन तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सज्जीवने जननी चूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममता ग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधन्ते नीलोऽपि रागमधिकं जनयन् पुरारेः लीलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वत्पाङ्गपातः कामद्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चल दृगञ्चलमेकला ते आश्चर्यमम्ब भजतां झटिति स्वकीय सम्पर्क एव विदुनोति समस्तबन्धान् कुण्टीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेह भवानुरागः रक्षोपकारमनिशं जनयञ्जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिव लोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातं माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्द्यगिरि कुण्टनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेः चुलकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्री मैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संसृतवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्बोजकाननमिव अञ्चितकण्टकाबं भृङ्गेव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिः त्वदपाङ्गमाला। केशप्रभापटलनील वितानजाले कामाक्षि कुण्डलमणि छविदीपशोभे शङ्के कटाक्षरुचिः अङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभे ते अत्यन्तशीतलम् अतन्द्रयतु क्षणार्धम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मितादृतम् अपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान् मयि कामकोटि मन्दाक्षरागतरळीकृति पारतन्त्र्यात् कामाक्षि मन्तरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशालिचक्षुः आनन्दमेति मुहुः अर्धशशाङ्कमौलेः त्र्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गविहारसरसि करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहम् रूपं त्रिलोकनयनामृतम् अम्ब तेषां कामाक्षि येषु तव वीक्षणपारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलदौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मत्यबोधकमलाकरमम्बजाड्य स्तम्भे रमं मम मनो विपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्ष महाङ्कुशेन उद्वेलितस्तबकितैः ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरम् अनुग्रहकेसरीन्द्रः स्नेहादृतां विदलितोत्पलकन्तिचोरां जेतारमेव जगदीश्वरी जेतुकामः मानोद्धतो मकरकेतुरसौ दुनीते कामाक्षि तावक कटाक्षकृपाणवल्लीं श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथम् अस्थिरताञ्च दत्ते चौर्यञ्च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीप निवासलोलं प्रीत्यैव पाटयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिमसम्प्रदायं भ्रान्त्वा मुहुः स्तबकितस्मितपेनराशौ कामाक्षि वक्। तत्र रुचि सञ्चयवारिराशौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलित मेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामुहो कुवलयैश्च तथा चकोरैः कालाञ्जनञ्च तव देवी निरीक्षणञ्च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतन पावकस्य कामाक्षि नेत्ररुचि नीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरब्बलेशसमये तव वीक्षणः स कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वरणमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचये न पतत्यमून्ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिं कामाक्षि सन्ततमसौ हरिनीलरत्न स्तम्भे कटाक्षरुचि पुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैः मम चित्तहस्ति स्तम्भं च बद्धमपि मुञ्चति हन्त चित्रं कामाक्षि कार्ष्ण्यमपि सन्ततमञ्जनञ्च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहम् अनञ्जनताञ्च भूयः स्थैर्यञ्च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणा हरिणेक्षणायाः कामाक्षि तावककटाक्ष महेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविदौ मणिकुण्डलश्रीः नीराजनोत्सव तरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्म। तिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्तस्मितांशुकृत भस्मविलेपनेन कामाक्षि कुण्डलमणि द्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलित बिभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालीकृत तोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुक च कान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरात् अभिसारिकेव व्रीडानुवृत्ति रमणीकृत साहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्ति सरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनकेलनाय काषायमंशुकमिव प्रकटं ददानः माणिक्यकुण्डलरुचिं ममता विरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावककटाक्ष यतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलद मेचकिमा ततस्ते कामाक्षि शून्यम् उपमानमपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बं नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कतमामनन्ति शैत्येन निन्दति यतो अन्वहमिन्दुपादान् पातोरुहेण यदसौ कलहायते च ओष्ठप्रभा पटलविद्रुममुद्रिते ते भ्रूवल्लिवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारिबर पूरणलम्बमान कालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैर्धवलिता मणिकुण्डलांशु सम्पर्कलोहितरुचिः त्वदपाङ्गदारा कामाक्षि मल्लिकुसुमैः नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपा रसनिर्जराम्बः। सम्पर्कपक्ष्मलरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोः अभिलष्यमाणा दूर्वा कदम्बकविडम्बनम् आतनोति हृत्पङ्कजं मम विकास यतु प्रमुष्णन् उल्लासमुत्पलरुचेः तमसां निरोधा दोषानुषङ्गजडतां जगतां दुनानः कामाक्षि वीक्षणविलास दिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्ष तमः प्ररोरः प्रत्यङ्मुखं तु नयनं तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रं कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेष गताभिमानम् आगत्य तत्परिसरं श्रवणावतं स व्याजेन नूनम् अभयार्तनमातनोति। आश्चर्यमम्ब मदानाभ्युदयावलम्बः कामाक्षि चञ्चल निरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोस्तदेव विपरीततया मुनीनां जन्तो सकृत् प्रणमतो जगदीड्यताञ्च तेजास्विताञ्च निशिताञ्च मतिं सभायां कामाक्षि माक्षिक जरीमिव वैकरीञ्च लक्ष्मीञ्च पक्ष्मलयति क्षणवीक्षणन्ते कादम्बिनी किमयतेन जलानुषङ्गम् भृङ्गावली किमुररी कुरुतेन पद्मं किं वा कलिन्दतनया सहतेन भङ्गं कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावक तृणीकरणेऽपि दक्षः कामाक्षि बालकसुधाकर शेखरस्य अत्यन्तशीतलतमोऽपि अनुपारतन्ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूर परिवर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे तुङ्गं चिनत्तो तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरी कटाक्षकुटारधारा कामाक्षि घोरभवरोग चिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्ष भिषक्प्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अन्यस्य दुर्लभम् अपाङ्गमहौषधन्ते कामाक्षि देशिककृपाङ्कुरम् आश्रयन्तः नानातपोनियमनाशित पाशबन्धाः वासालयं तव कटाक्षम् अमुं महान्तः लब्ध्वा सुखं समाधियः विचरन्ति लोके साकूतसंलपित संभृतमुग्धहासं व्रीडानुरागसहचारी विलोकनं ते कामाक्षि कामपरिपन्थिनी मारवीर साम्राज्यविभ्रमदशां सफलीकरोति। कामाक्षि विभ्रमबलैक निधिर्विदाय भ्रूवल्लि चापकुटिलीकृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुखलाभम् अपाङ्गवीरः कामाङ्कुरैकनिलयः तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितस्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि नितराम् अमुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारताप मोहान्धकारजलदा गमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे चकरुचिः त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोः अवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवत् विकचीकरोति लज्जाबरो रजनिवन् मुकुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रम काल एव लीलातरङ्गितकटाक्ष रुचक्षणन्ते नीलालका मधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्द बिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनन्ते आकाङ्क्ष्यमाणफलदान विचक्षणायाः कामाक्षि तावककटाक्षक कामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाश बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति गणचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सतत स्नापितानि चित्रं कामाक्षि तावककटाक्ष निरीक्षणानि सन्दुक्षयन्ति मुहुः इन्धनराशिरीत्या मारद्रुहो मनसि मन्मथचित्रबाणुं कालाञ्जनप्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावं काञ्चीविहाररसिके कलुषार्तिचोरं कल्लोलयस्व मयि ते करुणाकटाक्षं क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूल गतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य। प्रान्तेन मां जननी काञ्चीपुरी विभूषे। कामाक्षि केऽपि सुजनाः त्वदपाङ्गसङ्गे कण्ठेन कन्दलित कालिमसम्प्रदायाः। उत्तंसकल्पित चकोरकुटुम्बपोषा नक्तन्दिवसप्रसवभू नयना भवन्ति। नीलोत्पलप्रसवकान्ति निर्दशनेन कारुण्यविभ्रमजुषा तव वीक्षणेन। कामाक्षि कर्म जलदेहे कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः। अत्यन्तचञ्चलम् अकृत्रिमम् अञ्जनं किं जङ्कारभङ्गिरहिता किमु भृङ्गमाला। धूमाङ्कुरः किमु कुताशनसङ्गहीनः कामाक्षि नेत्ररुचि नीलिमकन्दलिते। कामाक्षि नित्यमयम् अञ्जलिरस्तु मुक्ति बीजाय विभ्रममदोदय गूर्णिताय। कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवी दृगञ्चलाय। दर्पाङ्कुरो मकरकेतन विभ्रमाणां निन्दाङ्कुरो विदलितोत्पल चातुरीणां। दीपाङ्कुरो भवत मिश्र कदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः। कैवल्यदिव्यमणि रोहणपर्वतेभ्यः कारुण्यनिर्जरपयः कृतमञ्जनेभ्यः। कामाक्षि किङ्करित शङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः। अल्पीय एव नवम् उत्पलम् अम्बहीना मीनस्य वा सरणिः अम्बुरुहाञ्च किं वा। दूरे मृगीदृक् असमञ्च समञ्जनञ्च कामाक्षि वीक्षणरुचौ तव तर्कयामः। मिश्रीभवद्गरळ पङ्किलशङ्करोरस् सीमाङ्गणे किमपि रिङ्कणमाददानः। हेलावधूतललित श्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः। प्रौढीकरोति विदुषां नवसूक्तिदाटी चूताटवीषु बुधकोकिल लाल्यमानां। माध्वीरसं परिमलञ्च निरर्गलन्ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः। कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बु तरङ्गभङ्गीं। कामाक्षि किं तव कटाक्ष महाम्बुवाहः। जगर्ति देवि करुणा शुकसुन्दरी ते ताटङ्करत्नरुचि दाडिमकण्डशोणे। कामाक्षि निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्रनीलमणि पञ्जरमध्यभागे। कामाक्षि सत्कुवलयस्य सगोत्रभावा दाक्रामति श्रुतिमसौ तव दृष्टिपातः। किञ्च स्फुटं कुटिलतां प्रकटीकरोति। भ्रूवल्लरी परिचितस्य फलं किमेतत्? एषा तवाक्षि सुषमा विषमायुधस्य नाराच वर्षलहरी नगराजकन्ये शङ्के करोति शतदा हृदि धैर्यमुद्रां श्रीकामकोटि यदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशः स्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुं मारद्रुहा मुकुटसीमणि लाल्यमाने मन्दाकिनी पयसि ते कुटिलं चरिष्णुः कामाक्षि कोपरभसा ज्वलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संवलित मौक्तिककुण्डलांशु चञ्चत्श्रितश्रवणचामर चातुरीकः स्तम्भे निरन्तरम् अपाङ्गमये भवत्या बद्धश्च कास्ति मकरध्वजमत्तहस्ति यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावदचिरान् नमतां नराणाम् आविर्भवत्यमृतदीदिति बिम्बमम्ब संविन्मयं हृदयपूर्व गिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षः दित्सु समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलम् अनर्गलकर्मपाक काकोलहारि सुलभं सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षि नीलमिदम् इत्ययमेव भेदः अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः पातेन लोचनरुचेः तव कामकोटि पोतेन पातकपयोधि भयातुराणां पूतेन तेन नवकाञ्चनकुण्डलांशु वीतेन शीतलय भूधरकन्यके माम् इति कटाक्षशतकं सम्पूर्णं। श्रीगुरुभ्यो नमः।